श्रीमद् वाल्मीकि रामायणं बालकाण्डं सप्ततितमः सर्गः। ततो जनकः सपरिजनमनुजं कुशध्वजं समानिनाय मन्त्रिमुखाज्जनकाहूदो दशरथो विश्वामित्रादिभिः साकं सञ्जवनमाजगाम। राज्ञा प्रवर्तितश्च वसिष्ठो आराममिक्ष्वाकुवंशं प्रशशंस। ततः प्रभाते जनक कृतकर्मा महर्षिभिः उवाच वाक्यं वाक्यज्ञ शतानन्दं पुरोहितं। भ्राता मम महातेजा वीर्यवानति धार्मिकः कुशध्वज इति ख्यातः पुरी मध्यवसच्छुभाम्। वार्या फलकपर्यन्तां बिभन्निक्षुमतीं नदीं साङ्काशां पुण्यसाङ्काशं सङ्काशां विमानमिव पुष्पकं। तमहं द्रष्टुमिच्छामि यज्ञगोप्ता समेततः प्रीतिं सोऽपि महातेजा इमां भोक्ता मया सह। एवमुक्ते तु वचने शतानन्दस्य सन्निधौ आगता केचिदव्यग्रा जनकस्तान् समादिशत्। शासनात् नरेन्द्रस्य प्रययुः शीघ्रवाजिभिः समानेतुं नरव्याघ्रं विष्णुमिन्द्राज्ञया यथा। साङ्काश्यां ते समागम्य ददृशुश्च कुशध्वजं न्यवेदयन् यथा वृत्तं जनकस्य च चिन्तितम्। तद्वृत्तं नृपतिः श्रुत्वा धूतश्रेष्ठैर्महाजवैः आज्ञया तु नरेन्द्रस्य आजगाम कुशध्वजः। सददर्श महात्मानं जनकं धर्मवत्सलं सोऽभिवाद्य शतानन्दं जनकं छातिधार्मिकम्। राजाहं परमं दिव्यम् आसनं सोऽध्यरोहत। उपविष्टावुभौ तौ तु भ्रातरावभिमुद्युति प्रेषयामास तु वीरौ मन्त्रिश्रेष्ठं सुदामनं। गच्छ मन्त्रिपते शीघ्रम् इक्ष्वाकुममि ममित प्रभम् आत्मजै सह दुर्धर्षम् आनयस्व समन्त्रिणम्। औपकार्यान् सद्गत्वा तु रघूनां कुलवर्धनं ददर्श शिरसा चैनम् अभिवाद्ये तद्दब्रवीत्। अयोध्याधिपते वीर वैदेहो मिथिलाधिपः सत्त्वां द्रष्टुं व्यवसितः सोपाध्याय पुरोहितं। मन्त्रिश्रेष्ठवच श्रुत्वा राजा सर्षिगणस्तत। सबन्धुरगमत्तत्र जनको यत्र वर्तते राजा च मन्त्रिसहितः सोपाध्याय स बान्धवः। वाक्यं वाक्यविदां श्रेष्ठो वैदेहमिदमब्रवीत्। विदितं ते महाराज इक्ष्वाकुकुलदैवतं वक्ता सर्वेषु कृत्येषु वसिष्ठो भगवान् ऋषिः। विश्वामित्राभ्यनुज्ञातः सह सर्वैर महर्षिभिः। एष वक्ष्यति धर्मात्मा वसिष्ठो मे यथाक्रमम्। तूष्णीं भूते दशरते वसिष्ठो भगवान् ऋषिः। उवाच वाक्यं वाक्यज्ञो वैदेहं सपुरोधसम् अव्यक्त प्रभवो ब्रह्मा शाश्वतो नित्य अव्ययः। तस्मान् मरीचिः संयज्ञे मरीचेः कश्यपस्सुतः। विवस्वान् कश्यपज्ञे मनुर्वैवस्वत स्मृतः। मनुः प्रजापतिः पूर्वं इक्ष्वाकुश्च मनोसुतः। तमिक्ष्वाकुमयोध्यायां
राजानं विद्धि पूर्वकं इक्ष्वाकोस्तु सुतश्रीमान् कुक्षिरित्येव विश्रुतः कुक्षे रथात्मजः श्रीमान् विकुक्षीरुद उदपद्यत विकुक्षेस्तु महातेजा बाणः पुत्र प्रतापवान् बाणस्यतु महातेजा अनरण्यः प्रतापवान् अनरण्यात् पृथुर्जज्ञे त्रिशङ्कुस्तु पृथेरपि त्रिशङ्कोरभवत्पुत्रो धुन्धुमारो महायशः धुन्धुमारान् महातेजा युवनाश्वो महारथः युवनाश्वसुश्चासीन् मान्धाता पृथिवीपतिः मान्धातुस्तु सुतः श्रीमान् सुसन्धिरुद पद्यत सुसन्धेरपि पुत्रौ द्वौ ध्रुवं सन्धि प्रसेनजित् यजस्वी ध्रुवसन्धेस्तु भरतो नाम नामतः भरतातु महातेजासितो नाम जायत यस्यैते प्रतिराजान उदपद्यन्त शत्रवः हैहयास्थालजङ्घाश्च शूराश्च शशबिन्दवः तांश स प्रतियुध्यन्वै युद्धे राजा प्रवासितः हिमवन्तमुपागम्य भार्याभ्यां सहितस्तदा असितो पबलो राजा कालधर्ममुपोयिवान् द्वे चास्य भार्ये गर्भिण्यौ बभूवतुरिति श्रुतिः बभूवतुरिति श्रुतिः एका गर्भविनाशार्थं सपत्न्यै सगरं ददौ ततः शैलवरे रम्ये बभूवाभिरतो मुनिः भार्गवश्च्यवनो नाम हिमवन्तमुपाश्रितः तत्र चैका महाभागा भार्गवं देववर्चसं वन्दे पद्मपत्राक्षी काङ्क्षन्ति सुतमुत्तमम् तं ऋषिं साभ्युपागम्य कालिन्दी चाभ्यवादयन् सताम् अभ्यवदद्विप्रसु पुत्रेप्सुं पुत्रजन्मनि तव कुक्षौ महाभागे सुपुत्रस्सु महाबलः महावीर्यो महातेजा चिरान् सञ्जनिष्यति गरेण सहित श्रीमान् माशुचर्कमलेक्षणे व्यचनं क्षम नमस्कृत्य राजपुत्री पतिव्रता पत्या विरहिता तस्मात् पुत्रं देवी व्यजायत सपत्न्या तु रामस्तस्यै गरस्तस्यै दत्तो गर्भजिघांसया सपत्न्या तु गरस्तस्यै दत्ता गर्भजिघांसया सहतेन गरेणैव सञ्जात सगरो भवत् सगरस्यासमञ्जस्तु असमञ्जातशुभांशुमान् दिलीपोऽंशुमतः पुत्रो दिलीपस्य भगीरथः भगीरथात् ककुस्तश्च ककुस्ताश्च रघुस्तथा रघोस्तु पुत्रस्तेजस्वी प्रवृद्धपुरुषादकः कल्माषपादोऽप्यभवत् तस्माज्जातस्तु शङ्खनः सुदर्शनशङ्कनश्च अग्निवर्णसुदर्शनात् शीघ्रगस्वग्निवर्णश्च शीघ्रगस्य मरुसुतः मरो मरो प्रशुश्रुकस्त्वासीत् अम्बरीष प्रशुश्रुकान् अम्बरीषस्य पुत्रोऽभून् नघुषस्य महीपतिः नघुषस्य ययातिस्तु नाभागस्तु ययातिजः नाभागस्य बुभुवाच वाच अजाध दशरथोऽभवत् अस्माद् दशरथाञ्जातौ
भ्रातरौ राम लक्ष्मणौ आदिवंश विशुद्धानां राज्ञां परमधर्मिणां इक्ष्वाकुकुलजातानां वीराणां सत्यवादिनां रामलक्ष्मणयोरर्थे त्वत्सुते वरये नृप सदृशाभ्यां नरश्रेष्ठ सदृशे धातुमर्हसि इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे सप्ततितमः सर्गः।